श्रीमद्भागवते महापुराणे पंचमस्कन्धे अथ विंशोऽध्यायः। श्रीशुक उवाच अतः परं प्रक्षादीनां प्रमाणलक्षणसंस्थानतो वर्षविभाग उपवर्ण्यते। जम्बूद्वीपोऽयं यावत् प्रमाणविस्तारः तावता क्षारोदधिना परिवेष्टितो यथा मेरुर्जम्बुवाख्येन लवणोदधिरपि ततो द्विगुणविशालेन प्लक्षाख्येन परिक्षिप्तो यथा परिखा बाह्योपवनेन। प्लक्षो जम्बूप्रमाणो द्वीपाख्याकरो हिरण्मय उत्थितो यत्राग्निरुपास्ते सप्तजिह्वस्तस्याधिपतिः प्रियव्रतात्मज युग्मजिह्वः स्वं द्वीपं सप्तवर्षाणि विभज्य सप्तवर्षनामभ्य आत्मजेभ्य आकलय्य स्वयमात्मयोगेनोपरराम। शिवं यवसं सुभद्रं शान्तं क्षेमममृतमभयमिति वर्षाणि तेषु गिरयो नद्यश्च सप्तैवाभिज्ञाताः। मणिकूटो वज्रकूट इन्द्रसेनो ज्योतिष्मान् सुपर्णो हिरण्यष्ठीवो मेघमाल इति सेतुशैलाः। अरुणा नृम्णा आङ्गिरसि सावित्री सुप्रभाता ऋतंभरा सत्यंभरा इति महानद्यः। यासां जलोपस्पर्शनविधूतरजस्तमसो हंसपतङ्गोर्ध्वायन सत्याङ्गसंज्ञाश्चत्वारो वर्णाः सहस्रायुषो विबुधोपमसन्दर्शनप्रजननाः स्वर्गद्वारं त्रय्या विद्यया भगवन्तं त्रयीमयं सूर्यमात्मानं यजन्ते। प्रत्नस्य विष्णोरूपं यत् सत्यस्यर्थस्य ब्रह्मणः अमृतस्य च मृत्योश्च सूर्यमात्मानमीमहीति। प्लक्षादिषु पञ्चसु पुरुषाणामायुरिन्द्रियमोजः सहोबलं बुद्धिर्विक्रम इति च सर्वेषामुत्पत्तिकी सिद्धिरविशेषेण वर्तते। प्लक्षस्वसमानेन इक्षुरसोदेनावृतो यथा तथा द्वीपोऽपि शाल्मलो द्विगुणविशालः समानेन सुरोदेनावृतः परिवृङ्क्ते। यत्र हवै शाल्मली प्रक्षायामा यस्यां वावकिल निलयमाहुः भगवतश्छन्दस्तुतः पदत्रिराजस्य सा द्वीपहूदये उपलक्ष्यते। तद्वीपाधिपतिः प्रियव्रतात्मजो यज्ञबाहुः स्वसुतेभ्यः सप्तभ्यस्तन्नामानि सप्तवर्षाणि व्यभजत्। सुरोचनं सौमनस्यं रमणकं देववर्षं पारिभद्रमाप्यायनम् अभिज्ञातमिति। तेषु वर्षाद्रयो नद्यश्च सप्तैवाभिज्ञाताः स्वरसः शतशृङ्गो वामदेवः कुन्दो मुकुन्दः पुष्पवर्षः सहस्रश्रुतिरिति। अनुमतिः सिनीवाली सरस्वती कुः रजनी नन्दा राकेति। तद्वरुषपुरुषाः श्रुतधर वीर्यधर वसुन्धर इषन्धर संज्ञा भगवन्तं वेदमयं सोममात्मानं वेदेन यजन्ते। स्वगोभिः पितृदेवेभ्यो विभजन् कृष्णशुक्लयोः प्रजानां सर्वासां राजान्धः सोमो न आस्त्विति। एवं सुरोदाद्बहिः तद्विगुणः समानेनावृतो घृतोदेन यथा पूर्वः। कुशद्वीपो यस्मिन् कुशस्तम्भो देवघृतः तद्वीपाख्याकरो ज्वलन इवापरः स्वषष्परोचिषा दिशो विराजयति। तद्वीपपतिः प्रयव्रतो राजन् हिरण्यरेतो नाम स्वं द्वीपं सप्तभ्यः स्वपुत्रेभ्यो यथाभागं विभज्य स्वयं तप आतिष्ठत। वसुधानदृढरुचिनाभिगुप्तः तुल्यव्रतविविक्तवामदेवनामभ्यः। तेषां वर्षेषु सीमागिरयो नद्यश्चाभिज्ञाताः सप्त सप्तैव।
चक्रः चतुःशृङ्गः कपिलः चित्रकूटो देवानीक ऊर्ध्वरोमा द्रविण इति रसकुल्या मधुकुल्या मित्रविन्दा श्रुतविन्दा देवगर्भा घृतच्युता मन्त्रमालेति यासां पयोभिः कुशद्वीपौकसः कुशलकोविदाभियुक्तकुलकसंज्ञा भगवन्तं जातवेदसरूपिणं कर्मकौशलेन यजन्ते परस्य ब्रह्मणः साक्षात् जातवेदोऽसि हव्यवाट् देवानां पुरुषाङ्गानां यज्ञेन पुरुषं यजेति तथा घृतोदाद्बहिः क्रौञ्चद्वीपो द्विगुणः स्वमानेन क्षीरोदेन परित उपक्लुप्तो वृतो यथा कुशद्वीपो घृतोदेन यस्मिन् क्रौञ्चो नाम पर्वतराजो द्वीपनाम निर्वर्तक आस्ते योऽसौ गुहप्रहरणोन्मथितनितम्बकुञ्जोऽपि क्षीरोदेनासिच्यमानो भगवता वरुणेनाभिगुप्तो विभयो बभूव तस्मिन्नपि प्रय्यव्रतो घृतपृष्ठो नामाधिपतिः स्वे द्वीपे वर्षाणि सप्त विभज्य तेषु पुत्रनामसु सप्तरिक्तादान् वर्षपान्निवेश्य स्वयं भगवान् भगवतः परमकल्याणयशस आत्मभूतस्य हरेश्चरणारविन्दम् उपजगाम आमो मधुरुहो मेघपृष्ठः सुधामा भ्राजिष्ठो लोहितार्णो वनस्पतिरिति घृतपृष्ठसुताः तेषां वर्षगिरयः सप्तसप्तैव नद्यश्चाभिख्याताः शुक्लो वर्धमानो भोजन उपबर्हिनो नन्दो नन्दनः सर्वतो भद्र इति अभया अमृतौघा आर्यका तीर्थवती वृत्तिरूपवती पवित्रवती शुक्लेति यासामम्भः पवित्रम् अमलमुपयुञ्जानाः पुरुषऋषभद्रविनदेवकसंज्ञा वर्षपुरुषा आपोमयं देवमपां पूर्णेनाञ्जलिना यजन्ते आपः पुरुषवीर्यास्थ पुनन्तिर्भूर्भुवस्सुवः तानः पुनीतामीवघ्नीः स्पृशतामात्मना भुव इति एवं पुरस्तात् क्षीरोदात्परित उपवेशितः शाकद्वीपो 32,00,000 समानेन च दधिमण्डोदेन परीतो यस्मिन् शाको नाम महीरुहः स्वक्षेत्रव्यपदेशको यस्य महासुरभिगन्धः तं द्वीपमनुवासयति तस्यापि प्रय्यव्रत एवाधिपतिः नाम्ना मेधातिथिः सोऽपि विभज्य 7 वर्षाणि पुत्रनामानि तेषु स्वात्मजान् पुरोजव मनोजव पवमानधूम्राणीक चित्ररेफ बहुरूप विश्वधारसंज्ञान् निधाप्य अधिपतीने स्वयं भगवत्यनन्त आवेशितमतिः तपोवनं प्रविवेश एतेषां वर्षमर्यादागिरयो नद्यश्च सप्त सप्तैव ईशानौ ऋशृङ्गो बलभद्रः शतकेसरः सहस्रस्रोतो देवपालो महानस इति अनघ आयुर्दा उभयस्पृष्टिः अपराजिता पञ्चपदी सहस्रश्रुतिः निजधृतिरिति तद्वृषपुरुषा ऋतव्रत सत्यव्रत दानव्रतानुव्रतनामानो भगवन्तं वायुवात्मकं प्राणायामविधूतरजस्तमसः परमसमाधिना यजन्ते अन्तः प्रविश्य भूतानि यो बिभर्त्यात्मकेतुभिः अन्तर्यामीश्वरः साक्षात् पातु नो यद्वशे स्फुटम् एवमेव दधिमण्डोदात् परतः पुष्करद्वीपः ततो द्विगुणायामः समन्तत उपकल्पितः समानेन स्वादूदकेन समुद्रेण बहिरावृतो यस्मिन् बृहत्पुष्करं ज्वलनशिखामलकनकपत्रायुतायुतं भगवतः कमलासनस्याध्यासनं परिकल्पितम् तद्वीपमध्ये मानसोत्तरनामैक एव अर्वाचीनपराचीनवर्षयोः मर्यादाचलो अयुतयोजनोच्छ्रायायामो यत्र तु चतसृषु दिक्षु 4 पुराणि लोकपालानाम् इन्द्रादीनां यदुपरिष्टात् सूर्यरथस्य मेरुं परिभ्रमतः संवत्सरात्मकं चक्रं देवानाम् अहोरात्राभ्यां परिभ्रमति तद्वीपस्याप्यधिपतिः प्रय्यव्रतो वीतिहोत्रो नाम
एतस्यात्मजो रमणकधातकिनामानौ वर्षपति नियुज्य स स्वयं पूर्वजवत् भगवत्कर्मशील एवास्ते तद्वरुषपुरुषा भगवन्तं ब्रह्मरूपिणं सकर्मकेन कर्मणा आराधयन्तीदं चोदाहरन्ति यत्तत्कर्ममयं लिङ्गं ब्रह्मलिङ्गं जनोर्चयेत् एकान्तमद्वयं शान्तं तस्मै भगवते नम इति। ऋषिरुवाच ततः परस्ताल्लोकालोकनामाचलो लोकालोकयोरन्तराले परित उपक्षिप्तः यावन्मानसोत्तरमेर्वोरन्तरं तावती भूमिः काञ्चन्यन्या आदर्शतलोपमा यस्यां प्रहितः पदार्थो न कथञ्चित् पुनः प्रत्युपलभ्यते तस्मात् सर्वसत्त्वपरिहृतासीत् लोकालोक इति समाख्या यदनेनाचलेन लोकालोकस्यान्तर्वर्तिनावस्थाप्यते स लोकत्रयान्ते परित ईश्वरेण विहितो यस्मात् सूर्यादीनां ध्रुवापवर्गाणां ज्योतिर्गणानां गभस्तयो अर्वाचीनां स्त्रीन्लोकाना वितन्वाना न कदाचित् पराचीना भवितुमुत्सहन्ते तावदुन्नहनायामः एतावान् लोकविन्यासो मानलक्षणसंस्थाभिः विचिन्तितः कविभिः स तु 50कोटिगणितस्य भूगोलस्य तुरीयभागोऽयं लोकालोकाचलः तदुपरिष्टाच्चतुश्वासासु आत्मयोनिना अखिलजगद्गुरुणा अधिनिवेशिता ये द्विरदपदय ऋषभः पुष्करचूडो वामनो अपराजित इति सकललोकस्थितिहेतवः तेषां स्वविभूतीनां लोकपालानां च विविधवीर्योपबृंहणाय भगवान् परममहापुरुषो महाविभूतिपतिः अन्तर्याम्यात्मनो विशुद्धसत्त्वं धर्मज्ञानवैराग्यैश्वर्यादि अष्टमहासिद्ध्युपलक्षणं विश्वक्सेनादिभिः स्वपार्षदप्रवरैः परिवारितो निजवरायुधोपशोभितैः निजभुजदण्डैः सन्धारयमानः तस्मिन् गिरिवरे समन्तात् सकललोकस्वस्थय आस्ते आकल्पमेवं वेषं गत एष भगवान् आत्मयोगमायया विरचितविविधलोकयात्रा गोपीठायेत्यर्थः योऽन्तर्विस्तार एतेन ह्यलोकपरिमाणञ्च व्याख्यातं यद्बहिर्लोकालोकाचलात् ततः परस्ताद्योगेश्वरगतिं विशुद्धामुदाहरन्ति अण्डमध्यगतः सूर्यो द्यावा भूम्योर्यदन्तरं सूर्याण्डगोलयोर्मध्ये कोट्यस्युः 25 मृतेण्ड एष एतस्मिन् यदभूत्ततो मार्तण्ड इति व्यपदेशः हिरण्यगर्भ इति यत् हिरण्याण्डसमुद्भवः सूर्येण हि विभज्यन्ते दिशःखं द्यौर्महीभिदा स्वर्गापवर्गौ नरका रसौकांसि च सर्वशः देवतिर्यं मनुष्याणां सरीसृपसवीरुधां सर्वजीवनिकायाणां सूर्य आत्मा दृगीश्वरः इति श्रीमद्भागवते महापुराणे पारमहंस्यासंहितायां पंचमस्कन्धे 20ोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनामसंकीर्तनं गोविन्द गोविन्द।